ॐ महागणपतये नमः आदित्यहृतयस्तोत्रं जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणसमिता पापक्लेश दुःखसत्यनाशाम् अरुडकिरणगम्यम् आदिम् आदित्यमूर्तिं सकलभुवनवन्द्यं भास्करं तं नमामि ततो युद्धपरिश्रान्तं समरे चिन्तया रावणं जागृतो दृष्ट्वा युद्धाय समुपस्थितं दैव दैश्च समागम्य दृष्टुमव्याघोरणं उपगम्य प्रवीत्रामम् भगवान् ऋषिः राम राम मघापाहो ऋणुभुयं सनादनम् येन सर्वा वच्च समरे विजयष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावकं च भेनित्यम् अक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं शर्वपापप्रणाचनं चिन्ताचोगप्रथमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्रन्तं देवासुरनमस्कृतं पूजयष्वविवस्वन्दं बाघरं भुवनेश्वरं सर्वदेवा महो एषः तेजश्विरश्मिवनः एष देवाशुरघनान् लोकान् वाधिगपत्थिभिः येष ब्रह्मा च विष्णो च शिवश्चन्दप्रजापतिः महेन्द्रोदनदक्कालो यमः सोमो यपां पतिः पितरो वसवः साद्याश्विनो मरुदो मनुः वायुर्वग्निप्रचाप्राणा ऋदुगर्ता प्रभाहरः आदित्यसविधा सूर्यककभूषकभक्तिमान् सुवर्णचतुःसो भानु हिरण्यरेतादिवाहरः अरिचच्छाची सप्तसप्तिर्मरीचिमान् चिमिरोन्मदनशम्भु द्वट्टमार्दाण्ड अंशुमान् हिरण्यगर्भशिशिरः तपनो भास्करोरविः अग्निगर्भोऽधिते पुत्र तङ्कशिशिरनाः सनः व्योमनादतमोपेडी रुप्यदुःसामपारहः घनवृष्टि अपामित्र विन्द्यवीरिप्लवङ्कमः आतपीमण्डली मृत्यु पिङ्गलशर्वदावनः कविविश्वमघातेजो रक्तसर्वोद्भवोद्भवः नक्षत्रग्रगधाराणा मदिभविश्वभावनः तेजसामवि तेजस्वी वादधात्मा नमोऽस्तु दे नमभूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्घणानां पतये दीनाधिपतये नमः जयाय जय भद्राय आर्यस्वाय नमो नमः नमो नमो सहस्रांसो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्काय नमो नमः नमः पद्मप्रभोधाय प्रसण्ठाय नमो नमः ब्रह्मेतानाच्युदेशाय सूर्याय आदित्यवत्सदे पार्श्वदे सर्वभक्षाय रौद्राय बभुक्षे नमः तमुग्नाय हिमग्नाय शतृघ्नाय हमिदात्मने कृतघ्नग्नाय देवाय ज्योतिषां पदये नमः तप्तसामीकरापाय अग्नये विश्वकर्मणे नमस्तमोऽपि निज्ञाय गृणये लोकसाक्षिणे नाचयत् एष वैभूतं तदेव सृजुति प्रभुः पायत्येष धेष वर्त्येष कपस्थिभिः एष सुेषि जागर्ति पूदेषु परिनिष्ठितः एष ये वाक्रिवोद्रं फलं सैवाग्निवोद्रिणां वेदा चक्रदवच्चैव क्रदूनां फलमेव च यानि कृकेषु सर्व एष रविप्रभुः येन मा भतृकृत्येषु गान्तारेषु पयेषु स कीर्तयन् पुरुषः कश्चित् नावधीदधिराघवः पूजयस्वैनं एकाग्रह देवदेवं जगत्पथीं एतत् चत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महापाहो दं वदिष्यवि एवमुक्त्वा तथा गस्थ्यो जगाम च यथा कथं भवत्तथा धारयामास सुग्रीवो राघवप्रयदात्मवान् आदित्यं प्रोक्ष्य जद्वारु परम् अर्षमवाप्तवान् त्रिराज्यं याच्छुषिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रोक्ष्य हृद्धात्मा युक्ताय समुबाघमत् सर्वयत्तेन न मखता पते दस्योद्धृथोपपत् अदरविरवरत् निरीश्य रामं मुदितमना परमं प्रगृश्यमानः नितिशरबलिशङ्ख्यं विजित्वा सुरहण वसत्वरेदे आदित्यहृदयम् अमाप्तम्